ओम धाता पुरस्ताद्यमुदादहारा शक्र प्रविद्वान् प्रतिशस्ततस्रः तमेवं विद्वानमृतयः भवति नान्यः पन्था अजनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं विश्वनारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वनारायणगो हरिः विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पदं विश्वस्यात्मेस्तरगं शास्ततगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायणः परः नारायण परं ब्रह्मदत्तं नारायणः परः नारायण परो ध्याता ध्यानं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तद्बहिस्तदत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविनो समुद्रेऽन्तं विश्वशम्भुवम् पद्मकोशप्रतीकाशको हृदयं चाप्यथो मुखम् अथो दृष्ट्यापि दस्यान्ते नाभ्यापि परितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगो शिलाभिस्तुलं वत्याकोशसन्निभम् तस्यान्ते सुषिरगो सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानक्तिर्विश्वार्तिर्विश्वतो मुखः सोऽग्रभुग्भजं तिष्ठन् आहारमजरः कविः तिर्यगोर्ध्वमधशारीरस्पजस्तस्य सन्तता सन्तापयति स्वं देहमापाततलपस्तकः तस्य मध्ये पह्निशिखा अणीयोर्ध्वाव्यवस्थितः नीलतो यदमध्यस्थाद् विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीताभा स्वस्यनूपमा तस्याश्चिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चेन्द्रः साक्षरः परमस्वराड् अर्थगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्।